सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपात् स भूमिकौ सर्वस्य पृथ्वात्यतिष्ठद्दशाङ्गुलम् पुरुष एवेतकौ सर्वं यद्भूतं जश्च भाव्यम् भूतामृतत्वशेषानो जतन्नेनातिरोहति एतावानस्य महिमातो जायाश्च पुरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्व उदेत् पुरुषः पादोऽस्येहा भवत् पुनः ततो विख्वं व्यक्रामत्साशनानशने अभि ततो विराड जायत विराट मया कृष्णेन निहताः सार्जुनेन रणेषु ये प्रवर्तयिष्यन्त्यसुरा स्ते त्वधर्मं यदाक्षितो धर्मदेवा तदा भक्ताद् अहं नारायणो मुनि जनिष्ये कौशले देशे भूमो हि समगो द्विजः मुनिशापानृतां प्राप्ता नृषिंस्तात तथोद्धवम् ततो वीतसुरेभ्योऽहं सद्धर्मं स्थापयन् सद्धर्मं स्थापयन् बोलो स्वामीनारायण भगवाननी जय। श्री हरि कृष्ण महाराजनी जय। श्री राधा रमण देवनी जय। श्री लक्ष्मी नारायण देवनी जय। श्री नर नारायण देवनी जय। श्री गोपीनाथ जी महाराजनी जय। श्री मदन मोहन जी महाराजनी जय। श्री कष्टभंजन देवनी जय। अथ 29 सुव्रत उवाच स्वामिनारायणाय स्वाहा हरिः प्राप्तो नयनः स्वधर्मान् गुरुणोद्दितान् पालयन् पीतरो प्रीत्यास्ति सेवे नृपसत्तम स्वामिनारायणाय स्वाहा ततो गृहं जिहासुः स्वं स्वावतारप्रयोजनं धर्मसंस्थापनं कर्तुं भूतले स व्यचिन्तयत् स्वामिनारायणाय स्वाहा विजित्योत्पथगामिनी वृन्दानि विबुधद्विषां धर्मः स्थाप्यो मया भूमौ साम्प्रतं यत्कृते जनि स्वामिनारायणाय स्वाहा अद्यैव जह्यां गेहं चेन्मत्प्राप्ताति सुखौ तदा वितद्विषद्भुरि भयो भवेतां दुःखिता विमौ स्वामिनारायणाय स्वाहा पीतरो मद्वियोगार्तिं सोढुं नैव हि शक्नुतः अत एतो विप्रशापान् मोचयित्वा सृजाम्यदः स्वामिनारायणाय स्वाहा एवं सगूढसङ्कल्पो वेदाध्ययनकैतवात् तत्रोवास भजन् रामं कृष्णं च निगमादरः स्वामिनारायणाय स्वाहा विद्यागुरुं तु पीतरं नान्यं विद्यावतां नृणां स चकार ततोऽध्येत तृतीयं वेदमादितः स्वामिनारायणाय स्वाहा तीव्रबुद्धितया वेदम् अल्पकालेन विस्मयं तातमन्यांश्च विदुषः प्रापयन्न समापयत् स्वामिनारायणाय स्वाहा ततः काव्यानि शास्त्राणि पुराणानि पपाठ च महाभाष्यादि यत्किञ्चित् धर्मो वेद तदध्यगात् स्वामिनारायणाय स्वाहा धर्मोऽथ जरसम्प्राप्तां दृष्ट्वा साङ्ख्यमुपाश्रितः तीव्रं वैराग्यमापन्नः कृष्णध्यानपरोऽभवत् स्वामिनारायणाय स्वाहा स्वधर्मज्ञान वैराग्य योगान् भक्तिं च तत्त्वतः
यथानुभूति पुत्राय यथा शास्त्रमुपादिशत् स्वामिनारायणाय स्वाहा माहात्म्यं स्वगुरोस्तस्मै सौराष्ट्रादिषु तत्स्थितिं यथावदात्मजायाः रीतिं च स्वाधनोऽखिलां स्वामिनारायणाय स्वाहा विद्याभिश्च गुणैः सर्वैः पितृतुल्यो महाशयाः आसीत् सोल्पेन कालेन मान्यः पूज्यस्तथा नृणां स्वामिनारायणाय स्वाहा स्वगृहे प्रत्यहं पित्रा वाच्यमानं च सो शृणोत् श्रीमद्भागवतं नाम पुराणं येकचेतसा स्वामिनारायणाय स्वाहा महाभारतं श्रोषित् पितुरेव ततोऽखिलं सप्तखण्डात्मकं स्कान्दं पुराणमखिलं च सः स्वामिनारायणाय स्वाहा आर्षः सर्वः स्मृतिश्चाथ धर्मशास्त्राण्यनाकुलः धर्मप्रियः स शुश्राव पितुरेव नराधिप स्वामिनारायणाय स्वाहा ततः कुशाग्रधिस्तेषां सारं निजमनीषया स निश्चित स्वपाठार्थं लिलेख च पृथक् पृथक् स्वामिनारायणाय स्वाहा श्रीमद्भागवतास्कन्धं पञ्चमं दशमं च सः श्रीवासुदेवमाहात्म्यं स्कान्दाच्चाप्यलिखत् पृथक् स्वामिनारायणाय स्वाहा ततः श्रीभगवद्गीतां नीतिं वेदुरकिं च सः विष्णोर्नाम सहस्रं चेत् लिखित भारतात्रयं स्वामिनारायणाय स्वाहा ततः स धर्मशास्त्राणां सर्वेषां सारमुत्तमम् एकमेवालिखत् प्रीत्या याज्ञवल्क्यस्मृतिं पृथक् स्वामिनारायणाय स्वाहा लिखित्वेत् हरिः पित्रे चतुष्टयमदिदृशत् प्रसन्नस्तेन सो जानात् तद्बुद्धिं मतिमानुषीं स्वामिनारायणाय स्वाहा प्राह चास्यान्वहं पाठं स्वावकाशानुसारतः कुरुत्वं कृष्णपूजान्ते सत्सु श्रोतृषु वा कथां स्वामिनारायणाय स्वाहा ओमित्यादाय तद्वाक्यं तत्पाठं नित्यमाचरत् चकार च कथां तस्य श्रोतुकर्म मनोरमां स्वामिनारायणाय स्वाहा ततः सारचतुष्कस्य स्वक्षरां सूक्ष्मपत्रिकां विधाय पुस्तिकामेकां सोरक्षत् स्वान्तिके सदा स्वामिनारायणाय स्वाहा श्रीमद्भागवतादीनि प्रत्यहं तस्य शृण्वतः उपास्यदीः कृष्ण एव श्रुदढा समवर्तत स्वामिनारायणाय स्वाहा ततः पिता ददौ स्वीयसम्प्रदायानुसारतः सामान्यां वैष्णवीं दीक्षां तस्मै तां प्राप्तुमिच्छते स्वामिनारायणाय स्वाहा मन्त्रमष्टाक्षरं कार्ष्णं दत्त्वा च त्र्यक्षरं ततः उपादिशश्च सद्धर्मास्तस्मै विनयशालिने स्वामिनारायणाय स्वाहा ततस्तदुक्तरीत्यैव कृष्णार्चामाचरन् मुदा पालयामास सकलान् स्वस्मिन् सिद्धान् स्वतो वृषान् स्वामिनारायणाय स्वाहा ब्रह्मचर्यव्रतं भूमो पोषयन् लोकदुष्करम् ईशोऽपि जनशिक्षार्थमाचचार स्वयं नृप स्वामिनारायणाय स्वाहा कृष्णमित्थं भजन् नित्यं सच्छास्त्राभ्यासमाचरन् जनेरेकादशं वर्षं हरिशर्मास आप्तवान् स्वामिनारायणाय स्वाहा असुराः शतशस्तत्र मिलित्वा युथशो मुहुः आययुः स्वरिपुं कृष्णं विशंस्त्र हन्तुमद्यता स्वामिनारायणाय स्वाहा दम्भात्तवैष्णवाकल्पा बलिनोरुणलोचनाः करालकरवालादिशस्त्रपाणय उन्मदाः स्वामिनारायणाय स्वाहा सर्वेऽपि ते नीलकण्ठ योगेनेव विमोहिताः परस्परोत्थारी भावा जग्नुः शस्त्रे परस्परस्परं स्वामिनारायणाय स्वाहा यथा संशप्तकाः पूर्वं त्वाष्ट्रास्त्रेण किरीटिनः मूढः परस्परं हत्वा मृतास्तेऽपि तथा मृताः स्वामिनारायणाय स्वाहा तत्रागतांस्तु देवारिन् पराभाव्येत्थमीश्वरः एच्छात् पराभावयितुं देशान्तरगतानपि स्वामिनारायणाय स्वाहा ऊर्जे व्रतस्थाथ भक्तिः शुक्लाष्टम्यां महानिशि प्रापज्वरं व्रतकृशा शिथिलाङ्गासतेन सा स्वामिनारायणाय स्वाहा रामप्रताप प्रमुखा आनीय बिजशो गृहे कुर्वन्ति स्म यथा बुद्धि बन्धवस्तत्प्रतिक्रियां स्वामिनारायणाय स्वाहा
कृतस्तैरुक्प्रतीकारो नासीत् तत्तापशान्तये नवम्या निशीतां कृष्णो बोधयामास मातरं स्वामिनारायणाय स्वाहा अंतकालं विदंस्तस्याः सेवमानश्च तां सतु उपविश्यान्तिके प्राह ददत्स्वज्ञानमिच्छया स्वामिनारायणाय स्वाहा सच्छास्त्रसम्मतं मातः शृणुमद्वचनं हितं मायैव विष्णुः सर्वेषाम् अस्ति संश्रुतिकष्टदा स्वामिनारायणाय स्वाहा तस्यास्तु सन्निवृत्तिः स्यात् कृष्णे भक्त्यातितीव्रया स्वधर्मज्ञानवैराग्योपेतया मनसि स्थिरे स्वामिनारायणाय स्वाहा मायायास्तरणोपायो मूलस्य सकलापदाम् एष एव समीचीनो भवतीत्येव भाति मे स्वामिनारायणाय स्वाहा एवं सांख्यं च योगश्च पञ्चरात्रमुख्यान्यपि वदन्ति किल शास्त्राणि तद्विदश्च महर्षयः स्वामिनारायणाय स्वाहा सुव्रत उवाच स्वामिनारायणाय स्वाहा पुत्रस्येत्थं वचस्तस्याः शृण्वत्याः सादरं नृप स्मृतिर्बभूव हृदये यथा पूर्वं तदिच्छया स्वामिनारायणाय स्वाहा वर्णिवेशं ततः पुत्रं नारायणमवेत्यतं प्रपेदे शरणं प्रीत्ता विरक्तान्यत्र वस्तुषु स्वामिनारायणाय स्वाहा उत्थाय बद्धाञ्जलियुग्ममस्मै नत्वोपविश्याग्रत एव चास्य सम्प्राप्तसंसारविमुक्तिबुद्धिः पप्रच्छन्हि श्रेयससाधनं सा स्वामिनारायणाय स्वाहा इति श्रीसत्सङ्गिजीवने नारायणचरित्रे धर्मशास्त्रे प्रथमप्रकरणे विद्याध्ययनसामान्यदीक्षाग्रहणासुरयूथनिघातनिरूपणं नाम 31 स्वामिनारायणाय स्वाहा अथ हरिगीता पंचाध्यायी 32 सुव्रत उवाच स्वामिनारायणाय स्वाहा सर्वसद्गुणसम्पन्ना माता प्रेमवती हरिं नारायणावतारं स्वं पुत्रं प्रोवाच भूपते स्वामिनारायणाय स्वाहा प्रेमवत्युवाच स्वामिनारायणाय स्वाहा नमस्तुभ्यं भगवते हरये कष्टहारिणे नारायणाय ऋषये प्रपद्याय मुमुक्षुभिः स्वामिनारायणाय स्वाहा अज्ञानस्य निवृत्तिः स्यान् मायाख्यस्य यथाञ्जसा हरे संस्कृतिमूलस्य तथा मामनुषादिभो स्वामिनारायणाय स्वाहा ग्राम्यसौख्यविरक्ताहं त्वां प्रपन्नास्मि सन्मते अतो मुमुक्षवे मह्यं वक्तुमर्हसि यद्धितं स्वामिनारायणाय स्वाहा जानामि त्वामहं साक्षान्नारायणं ऋषिं प्रभुं कृतावतारं क्षेमाय भूतले सर्वदेहिनां स्वामिनारायणाय स्वाहा सत्वं ममाज्ञानमपाहराशु यथा तमोर्कः प्रकटप्रतापः स्वमायया गोपितदिव्यभावः सम्प्रार्थयामीति भवन्तमीशं स्वामिनारायणाय स्वाहा सूरत उवाच स्वामिनारायणाय स्वाहा एवं जनन्या प्रणयेन पुष्टो हरिः स्वतः सिद्धविशुद्धबोधः मुमुक्षवेद्यात्मिकशास्त्रमाद्यं प्रीतः सतस्ये नृपते जगाद स्वामिनारायणाय स्वाहा श्रीहरिः उवाच स्वामिनारायणाय स्वाहा शृणु मातर्हितं वच्मि भवत्यै शास्त्रसम्मतं मुमुक्षवे विरक्तायै निर्णीतं वेदवेदिभिः स्वामिनारायणाय स्वाहा श्रीकृष्णो भगवान् साक्षाद्यो विष्णुः पुरुषोत्तमः स एव सर्वभावेन सेवनीयो मुमुक्षुभिः स्वामिनारायणाय स्वाहा तस्यैव मायया लोको मोहितो याति संसृतिम् अतस्तं ये प्रपद्यन्ते तां तरन्ति त एव हि स्वामिनारायणाय स्वाहा सताम संगेन बुद्ध्वादो तन्माहात्म्यं तदाप्तया स्वधर्मज्ञानवैराग्य युजा भक्त्या स सेव्यतां स्वामिनारायणाय स्वाहा युक्ताङ्गैः
पुरुषैस्तु स्वधर्माद्यैस्त्रीभिर्भक्तिर्महाव्रते क्वापि केनापि विघ्नेन नैवेह प्रतिहन्यते स्वामिनारायणाय स्वाहा एतेष्वेकतमेनापि साहीनाङ्गेन चेद्भवेत् देशकालादिवैषम्ये तस्यां विघ्नो भवेत् ध्रुवं स्वामिनारायणाय स्वाहा कार्यकारणरूपाय मायायाः सर्वथैव तु विनिवृत्तिस्तयैव स्यान्नान्योपायेन वै नृणां स्वामिनारायणाय स्वाहा तस्यां तु विनिवृत्तायां शुद्धः कृष्णस्य सेवकः परमं याति तद्धामं यद्ब्रह्मेत्याहुरागमः स्वामिनारायणाय स्वाहा अनन्तं चाक्षयं तस्मिन् कालमायाभयोज्झिते धाम्नि सौख्यं समाप्नोति स्वमनोवाञ्छितं च सः स्वामिनारायणाय स्वाहा सुव्रत उवाच स्वामिनारायणाय स्वाहा वेदशास्त्रपुराणानां पञ्चरात्रागमस्य च सिद्धान्तं पुत्रवाक्यं सा श्रुत्वोवाचः पुनः प्रसूः स्वामिनारायणाय स्वाहा प्रेमवत्युवाच स्वामिनारायणाय स्वाहा सर्वशास्त्रार्थतत्त्वज्ञ सिद्धान्तोऽयं त्वयोदितः साङ्गया कृष्णभक्त्यैव मायायायन्निवर्तनं स्वामिनारायणाय स्वाहा तदेतत्तत्त्वतः सर्वं विवत्सामि महामते योषायामे यथा बोधः स्यात् तथा वक्तुर्मर्हसि स्वामिनारायणाय स्वाहा हरेर्माहात्म्यबोधाद्य स्वधर्माद्यङ्गसंयुता भक्तिः प्राप्यायतस्तेषां ब्रूहि लक्ष्माणि मे सतां स्वामिनारायणाय स्वाहा धर्मादीनां लक्षणानि विविच्य च पृथक् पृथक् ब्रूहि मे तत्त्वतः कृष्ण सर्वज्ञोऽस्ति यतो भवान् स्वामिनारायणाय स्वाहा सुव्रत उवाच स्वामिनारायणाय स्वाहा जनन्येत्थं स आपृष्टः पुरातनमुनिर्हरिः तामुवाचाद्रुतस्तस्याः सद्धर्मादिविवत्सया स्वामिनारायणाय स्वाहा श्रीहरिरुवाच स्वामिनारायणाय स्वाहा समीचीनं त्वया पृष्टमिदं सर्वहितावहम् आत्मनः श्रेय इच्छन्त्या मातर्वेद्यं बुधैरपि स्वामिनारायणाय स्वाहा साङ्गाय हेतुभूतानां भक्तेरादौ सतां सति लक्षणानि ब्रुवे तुभ्यं सेव्यानां हि मुमुक्षुभिः स्वामिनारायणाय स्वाहा दयालवः क्षमाशीलः सर्वजीवहितेच्छवः तितिक्षवस्यानुसूयाः शान्ता अनुदितारयः स्वामिनारायणाय स्वाहा अनीर्ष्यवश्च निर्वैरा निर्माणाश्च विमत्सराः यथोचितं मानदाश्च प्रियसत्यगिरस्तथा स्वामिनारायणाय स्वाहा जितकामा जितक्रोधा जितलोभाश्च निर्मदाः अहन्ता ममताहीनः स्वधर्मदृढवर्तनः स्वामिनारायणाय स्वाहा निर्दम्भाः शुचयो दान्ता रुजवो मितभाषिणः जितेन्द्रिया अप्रमत्ता निर्द्वन्द्वाधैर्यशालिनः स्वामिनारायणाय स्वाहा आकुति विचित्ति चापल्य रहिता निष्परिग्रहः बोधेन निपुणा आत्मनिष्ठः सर्वोपकारिणः स्वामिनारायणाय स्वाहा निर्भया निरपेक्षाश्च द्यूता दिव्यसनोज्झिताः श्रद्धालव उदाराश्च तपोनिष्ठा निरेनसः स्वामिनारायणाय स्वाहा त्यक्तग्राम्यकथावार्तः सत्शास्त्रव्यसनस्ततः विषयासक्तिरहिता आस्तिकाश्च विवेकिनः स्वामिनारायणाय स्वाहा मद्यमांसादिसंसर्गरहिताश्च दृढव्रताः पैशून्यस्तैन्यहीनाश्च परगृह्या प्रकाशकाः स्वामिनारायणाय स्वाहा जितनिद्राजिताहारः सन्तुष्टाः स्थिरबुद्धयः अहिंसवृत्तयो तृष्णाः सुखदुःखसमानस्तथा स्वामिनारायणाय स्वाहा अकार्यलज्जः स्वश्लाघान्यनिन्दाभ्यां विवर्जिताः यथोक्तब्रह्मचर्याश्च यमैश्च नियमैर्युताः स्वामिनारायणाय स्वाहा जित्तासना जित्प्राणाः श्रीकृष्णाङ्घ्रिदृढाश्रयाः कृष्णभक्तिपरा नित्यं कृष्णार्थ सकलक्रियाः स्वामिनारायणाय स्वाहा अवतारचरित्राणि कृष्णस्यानुदिनं मुदा शृण्वन्तः कीर्तयन्तश्च कृष्णध्यानपरायणाः स्वामिनारायणाय स्वाहा अयात भगवत भक्ति वर्जित क्षणमात्रकाः
एवं लक्षणसम्पन्ना ज्ञेयः सन्तस्त्वया नघे स्वामिनारायणाय स्वाहा एतेषामेव सङ्गेन साङ्गा भक्तिर्मुमुक्षुभिः कृष्णस्य प्राप्यते नूनं माहात्म्यज्ञानपूर्विका स्वामिनारायणाय स्वाहा एभ्यः कृष्णावताराणां चरित्रश्रवणं भवेत् अद्भुतानां चरित्राणां कृष्णस्य च भवेत् श्रुतिः स्वामिनारायणाय स्वाहा गोलोकाक्षरवैकुण्ठादिषु धामसु यत्प्रभोः अनन्तमस्ति चैश्वर्यं तदप्येभ्योऽवगम्यते स्वामिनारायणाय स्वाहा तथाक्षरार्णवस्थस्य व्याप्तस्य ब्रह्मतेजसा श्वेतदीपस्य माहात्म्यमेभ्य एवागम्यते स्वामिनारायणाय स्वाहा वृन्दावनस्य द्वार्वत्या विशालायाश्च बुध्यते अत्रत्य भगवद्धाम्नां माहात्म्यं चेभ्य एव हि स्वामिनारायणाय स्वाहा पुलहाश्रममुख्यानां क्षेत्राणां महतामपि गङ्गायम्यादितीर्थानां खण्डेऽस्मिन् भारते सतां स्वामिनारायणाय स्वाहा माहात्म्यं कृष्णसम्बन्धात् यद्यद् अस्त्यद्भुतं सतः तत्तच्चेभ्यः सर्वमपि ज्ञायते श्रोत्रिभिर्जनैः स्वामिनारायणाय स्वाहा सद्भ्य एतत् श्रुतेः कृष्ण माहात्म्यं सम्यगीयते तेनैव भक्तिः कृष्णे स्यात् स्वधर्मादिभिरन्विता स्वामिनारायणाय स्वाहा दृष्टा स्पृष्टा नता वा कृतपरिचरणा भोजिताः पूजिता वा सद्यः पुंसामघौघं बहुजनिजनितं घ्नन्ति ये वै समूलं प्रोक्तः कृष्णेन ये वा निजहृदयसमा यत्पदे तीर्थजातं तेषां मातः प्रसङ्गात् किमिह ननु सतां दुर्लभं स्यान्मुमुक्षोः इति श्रीसत्सङ्गी जीवने नारायणचरित्रे धर्मशास्त्रे प्रथमप्रकरणे हरिगीतायां सत्पुरुषलक्षणनिरूपणनाम 32 स्वामिनारायणाय स्वाहा। अथ 33 हरिरुवाच स्वामिनारायणाय स्वाहा। धर्मादीनां लक्षणानि भक्त्याङ्गानां थाम्बते कथयामि विविच्येव त्रयाणामि तत्त्वतः स्वामिनारायणाय स्वाहा। तत्र त्रयाणां लोकानां सेश्वराणां तु धारकः धारणीयश्च जीवेशैः सदा धर्मः स उच्यते स्वामिनारायणाय स्वाहा। धर्मनिष्ठस्तु पुरुषो हीनजातिकुलोऽपि यः सोऽपि ब्रह्मादिभिः पूज्यः श्लाघनीयश्च जायते स्वामिनारायणाय स्वाहा। धर्मच्युतश्चेत् ब्रह्मादिः ईश्वरोऽपि भवेत् क्वचित् तर्हि सोऽप्यल्पकैर्गर्यः स्यात् स्थेयं धर्म एव तत् स्वामिनारायणाय स्वाहा। स चापि वर्तते नृणां वर्णाश्रमविभागतः श्रुतिस्मृतिसदाचारे हि प्रमितो हि पृथक् पृथक् स्वामिनारायणाय स्वाहा। विप्रक्षत्रियविशूद्रा वर्णाश्चत्वार ईरिताः ब्रह्मचर्यं च गार्हस्थ्यं वनं न्यासस्तथाश्रमाः स्वामिनारायणाय स्वाहा। साधारणो विशेष्टेत्ये वं तेषां द्विजास्ति सह समासेनो भयविधिमपि ते वच्म्यहं शुभे स्वामिनारायणाय स्वाहा। अहिंसा सत्यमस्तेयं कामलोभक्रुधां जयः मद्यमांसपरस्त्यादेस्त्यागो व्यसनवर्जनं स्वामिनारायणाय स्वाहा। जातिसङ्करता हेतोर्वर्जनं पापकर्मणः सत्सेवा विष्णुभक्तिश्च धर्मः साधारणा नृणां स्वामिनारायणाय स्वाहा। शमोदमस्तपोज्ञानं दया श्रद्धा क्षमादयः स्वाभाविका हि विप्रस्य धर्म एते प्रकीर्तिताः स्वामिनारायणाय स्वाहा। शौर्यं धैर्यं बलोदार्ये साधु गोविप्ररक्षणं क्षत्रस्य सहजा धर्मः प्रोक्ता वार्ता विशस्तथा स्वामिनारायणाय स्वाहा। शुश्रूषणं द्विजातीनां धर्मः शूद्रस्य च नघे हिंसास्तेन्यादिरहितो धर्मोऽन्येषां कुलोचितः स्वामिनारायणाय स्वाहा। याजनादिश्च विप्रस्य क्षत्रस्यायुधधारणं व्यापारश्च विशोन्त्योस्य सेवोक्ता जीविकाक्रमात् स्वामिनारायणाय स्वाहा।
आपन्नयोर्वैश्यवृत्तिर्विप्रक्षत्रियोर्मता विशः शूद्रस्य तस्यापि कार्वादेः स्वैव चान्यदा स्वामिनारायणाय स्वाहा। त्रैवर्णिको यः संस्कारे हि सम्प्राप्तः स्याद्विजातीनां ब्रह्मचर्याश्रमे तिष्ठन् विद्याये स गुरुं श्रयेत् स्वामिनारायणाय स्वाहा। कौपिनाच्छादनादीनि वासांस्यावश्यकानि सः कार्पासान्यजिनोर्णादि रक्षेद्दण्डकमण्डलू स्वामिनारायणाय स्वाहा। जपमालां ब्रह्मसूत्रं बिभ्रूयाच्च जटः कृशान् अञ्जनाभ्यगन्धस्त्रग्भूषणादि विवर्जयेत् स्वामिनारायणाय स्वाहा। मुक्तेर्द्वारं महत्सङ्गः स्त्रेण सङ्गस्तु संसृतेः द्वारमस्तीति निश्चित्य कुर्यादाद्यं परं त्यजेत् स्वामिनारायणाय स्वाहा। अष्टधा वर्जनं स्त्रीणां तत्स्पर्शतु सर्वथा कुर्याद्वर्णिं गुरो भार्यामपि वन्देत् दुरतः स्वामिनारायणाय स्वाहा। प्राणिमात्रं च मिथुनीभूतं तु मतिपूर्वकं ब्रह्मचर्यव्रतधरो नैव विक्षेत कर्हिचित् स्वामिनारायणाय स्वाहा। अपि चित्रमयीं योषां देवता प्रतिमां विना क्वापि नेव स्पृशेद्वर्णिं गुरुं सेवेत भक्तितः स्वामिनारायणाय स्वाहा। कुर्यात् कालत्रये सन्ध्यावन्दनं प्रतिवासरं जपं च निजशक्त्यैव मौनं प्रातः प्रदोषयोः स्वामिनारायणाय स्वाहा। होमं प्रातस्तथा सायं कुर्याद् भिक्षाटनं च सः वेदाभ्यास परो नित्यं वसेत् गुरुकुले वशी स्वामिनारायणाय स्वाहा। साङ्गं वेदं सहार्थं च देशकालानुसारतः अधीत्य स यथाशक्ति समावर्तनमाचरेत् स्वामिनारायणाय स्वाहा। गृहीस्याद्विरक्तस्तु दत्त्वा च गुरुदक्षिणां विरक्तेष्ट्वेद्वनं न्यासं श्रद्धेद्वा नैष्ठिको भवेत् स्वामिनारायणाय स्वाहा। गृही बुभूषुः कुलजां सवर्णां वयसा वराम् अनिन्द्यामुद्वहेत् कन्यां न्यायेनोपार्जयेद्धनं स्वामिनारायणाय स्वाहा। स्नानं सन्ध्यात्रयं होमं तर्पणं विष्णुपूजनं स्वाध्यायं शक्तितः कुर्यात् विश्वदेवं च सोन्वहं स्वामिनारायणाय स्वाहा। प्रातः कुर्यादापदितु सन्ध्यां माध्याह्निकीमपि प्रातर्भवां च मध्याह्ने निशि सायन्तनीं तु सः स्वामिनारायणाय स्वाहा। सन्ध्यावन्दन गायत्री जप विष्णोर्नोब्जितः चतुर्वेद्यप्यसो विप्रः शूद्र एवं न संशयः स्वामिनारायणाय स्वाहा। अधौतं न स्पृशेद्वासः स्नात्वा कार्पाससम्भवम् अस्नातेनापवित्रेण स्पृष्टं धौतं च न स्पृशेत् स्वामिनारायणाय स्वाहा। विवाहकाले दायस्य विभागावसरेऽथवा द्विजातिरादधित्ताग्निं सतीं वित्तादिसम्भवे स्वामिनारायणाय स्वाहा। यथा कालं पोष्यवर्गं पोषयेन्न तु पीडयेत् अन्नाम्बुवस्त्रे रतिथिं पोषयेत् सर्वदा गृही स्वामिनारायणाय स्वाहा। नित्यं कुर्यात् सतां सङ्गं भक्तिं च नवदाहरे कुसङ्गं नैव कुर्वीत गृहासक्ति च मूढवत् स्वामिनारायणाय स्वाहा। जीवेभ्यः सकलेभ्योऽपि भक्तानेकान्तिकान् हरेः आधिक्येन विजानीयान् मानरक्षणार्हणादिषु स्वामिनारायणाय स्वाहा। अस्मादिभ्योऽत्र जीवेभ्यः श्रेष्ठाः सन्ति तृणादयः अन्नौषध्यादयस्तेभ्यस्तः श्रेष्ठाश्च विरुधः स्वामिनारायणाय स्वाहा। तत आम्रादयो वृक्षाः श्रेष्ठा देवद्रुमास्ततः स्थास्नुष्विति विशेषोऽस्ति चरेष्वथ वदामि तं स्वामिनारायणाय स्वाहा। पीपीलिकादितः श्रेष्ठा जीवास्तु शलभादय भ्रमराद्यास्ततेभ्यश्चटकः प्रमुखा मतः स्वामिनारायणाय स्वाहा। शशादयस्ततो जाद्यास्तेभ्यस्तेभ्यो गवादयः ततश्च मनुजास्तेषु वर्णाश्चत्वार उत्तमाः स्वामिनारायणाय स्वाहा। ब्राह्मणास्तेषु तेषु च स्वधर्मनिरतावराः ज्ञाननिष्ठस्तेषु तेषु भक्ता एकान्तिका हरेः स्वामिनारायणाय स्वाहा। तेभ्यः श्रेष्ठो न कोऽप्यस्ति सदास्ते तेषु यद्धरिः तारतम्यं विदित्वेत्थं बहुमान्या हरिश्रिताः स्वामिनारायणाय स्वाहा। य एवं न विजानीयात् सदसत्समाधिः सतु
दोषं महान्तमाप्नोति विवेकं विदधि तत स्वामिनारायणाय स्वाहा गन्धान् पुष्पस्रजो भूषा वस्त्रान्नादि च भक्तितः गृही निवेद्य हरये निषेवेत च वैष्णवः स्वामिनारायणाय स्वाहा देवान् पितृश्च तेरेव वासुदेवधियार्चयेत् यथा कालं च पित्रा देहे श्राद्धं कुर्याद् यथा विधि स्वामिनारायणाय स्वाहा अकृष्टपच्यैर्मुन्यन्नैः कर्तव्यं श्राद्धकर्म च व्रीह्याद्यैः कृष्टपच्यैर्वा धान्यस्तु शुचिभिः सति स्वामिनारायणाय स्वाहा मासं त्वापद्यपि क्वापि श्राद्धे देयं न कर्हिचित् अहिंसा धर्म परमा वैष्णवः पितरो यतः स्वामिनारायणाय स्वाहा मद्यं मांसं च यस्मै स्यात् निवेद्यं यस्य चाग्रतः स्याज्जीवहिंसा तं देवं देवीं चापि न मानयेत् स्वामिनारायणाय स्वाहा देशकालानुसारेण तीर्थानि च व्रतानि च कुर्वीत स यथा शास्त्रं स्वाधिकारानुसारतः स्वामिनारायणाय स्वाहा पुण्यदेशे पुण्यकाले पुण्यपात्रे विशेषतः पुण्यं कुर्वीत यत्किञ्चित् भवेदक्षयमेव तत् स्वामिनारायणाय स्वाहा आढ्यस्तु कारयेद्रम्यं दृढं श्रीविष्णुमन्दिरं वृत्तिदानेन पूजायाः प्रवाहं वर्तते हरेः स्वामिनारायणाय स्वाहा अहिंसान् वैष्णवान् यज्ञान् कुर्यात् प्रचुरदक्षिणान् वापि कूपतडागादीन् विस्मर्थांश्चापि कारयेत् स्वामिनारायणाय स्वाहा प्रचुराज्यसितेर्भोज्यैः साधु विप्रांश्च तर्पयेत् नावमन्येत तान् क्वापि सत्सु निष्कपटो भवेत् स्वामिनारायणाय स्वाहा नातिलोभी नातिकामी नातिक्रोधी न मत्सरी नातिमानी भवेत् क्वापि दयां कुर्वीत देहिषु स्वामिनारायणाय स्वाहा आसन्न सम्बन्धहीना विधवाः स्त्रीनरापदी न स्पृशेत् बुद्धिपूर्वं तु गृहस्थोऽपि कदाचन स्वामिनारायणाय स्वाहा स्वस्य मात्रा भगिन्यापि दुहित्रा वा कदाचन नैव तिष्ठेद्रहस्थाने गृही चापदमन्तरा स्वामिनारायणाय स्वाहा तीर्थादावात्मनो घातमात्मनश्च परस्य वा मुक्तयेऽपि न कुर्वीत धर्मनिष्ठः सदा भवेत् स्वामिनारायणाय स्वाहा स्त्रीभिः सभर्तृकाभिश्च देववत्स्वपतिः सदा सेव्यः पतिव्रता धर्मे स्थित्वा सन्त्यज्य चापलं स्वामिनारायणाय स्वाहा विधवाभिश्च नारीभिः पतिबुद्ध्या रमापतिः सेवनीयः स्वदेहश्च कर्षणीयो व्रतादिभिः स्वामिनारायणाय स्वाहा नेक्षेत न स्पृशेत् क्वापि स्वसम्बन्धिजनेतरं विधवा नरमात्रं च त्यागवान् योषितं यथा स्वामिनारायणाय स्वाहा पित्रा पुत्रादिना वापि विधवा दूरः स्थले आपत्कालं विनानेव सह तिष्ठेन् कदाचन स्वामिनारायणाय स्वाहा तृतीय आयुषो भागे गृहस्थो वनमाविशेत् सस्त्रीकः स्त्री सुशीला चेदन्यथा त्वे कलह स्वयं स्वामिनारायणाय स्वाहा तत्र ग्रीष्मे पञ्चतपा उदवासश्च शैशिरे आषाढ वर्षासु भवेद्विष्णुपरायणः स्वामिनारायणाय स्वाहा वन्येरेवाग्निहोत्रादि कुर्याद्धान्यफलादिभिः अग्न्यर्थं च कुटिं कुर्यात् स्वयं तु बहिरावसेत् स्वामिनारायणाय स्वाहा अकृष्टपच्चेरन्नाद्यैर्जीवेत् स्वमहुयुपायते यथाशक्ति वने स्थित्वा ततः संन्यासमाश्रयेत् स्वामिनारायणाय स्वाहा कन्थामेकां च कौपीने द्वे तदाच्छादने च सह बिभ्रूयाद्वाससी दण्डं वैणवं च कमण्डलुं स्वामिनारायणाय स्वाहा अष्टाक्षरं जपे नित्यं नारायण परो यतिः भक्तिमेव हरेः कुर्यात् ज्ञान विज्ञान संयुतः स्वामिनारायणाय स्वाहा वर्षाकालं विनैकत्र न वसेत् स्वत्वनापदि शुचिर्विप्रगृहे भैक्षं कुर्यान्नित्यं सकृन्मितं स्वामिनारायणाय स्वाहा एकादश्यादिनी हरेर्व्रतानि विधिना चरेत्
पालयेद् ब्रह्मचर्यं च जितात्मा च जितेन्द्रियः स्वामिनारायणाय स्वाहा वानप्रस्थश्च सन्न्यासो निषिद्धो भवतः कलौ अतो विरक्तो वर्णी वा गृहीत्रैवर्णिकोऽपि च स्वामिनारायणाय स्वाहा वासुदेवीं महादीक्षां गृहीत्वा वैष्णवो भवेत् स्वाश्रमस्थो ब्रह्मचर्यं पालयन् स हरिं भजेत् स्वामिनारायणाय स्वाहा त्यक्त्वा वा स्वगृहमसौ साधुमण्डलमध्यगः साधुशीलो भजेत् कृष्णं यथा प्राग्भरतो जडः स्वामिनारायणाय स्वाहा नेक्षित् न स्पृशेद् बुद्ध्या काष्ठजामपि योषितं हिरण्यादीनि धनं जाह्या त्यागीनि जहितोद्यतः स्वामिनारायणाय स्वाहा स्त्रीस्त्रेण सङ्ग एको हि मुक्तानामपि बन्धकृत् हरिमेकं विनास्तीति सर्वथा तं परित्यजेत् स्वामिनारायणाय स्वाहा ज्ञानं भक्तिस्तपो योगस्त्यागः सत्शास्त्रचिन्तनम् इत्यादयो गुणा व्यर्था भवन्ति स्त्रीप्रसङ्गतः स्वामिनारायणाय स्वाहा कृष्णाहिभ्य इव स्त्रीभ्यो मुमुक्षुर्बिभियात् ततः समाधिनिष्ठां प्राप्तोऽपि पुमांस्तादूरतस्त्यजेत् स्वामिनारायणाय स्वाहा कामं लोभं क्रुधं मानं ग्राम्यस्नेहरसेषणां द्वाराण्येव षडेतानि निरयस्येति सन्त्यजेत् स्वामिनारायणाय स्वाहा ब्रह्मचर्यं सोष्टविधं रक्षंस्त्यागि जितेन्द्रियः हरेर्नवविधां भक्तिं प्रीत्या कुर्वीत सर्वदा स्वामिनारायणाय स्वाहा विहीनां सेवया विष्णोरसो मुक्तिं चतुर्विधाम् अपि नेच्छेच्छ कैवल्यं तुच्छं स्वर्गादिकिं पुनः स्वामिनारायणाय स्वाहा विष्णुसेवेतराशेष वासनोन्मूलनोद्यतः अलब्धात्मप्रवेशावकाशोऽन्तः शत्रुभिश्च सह स्वामिनारायणाय स्वाहा देशकालक्रियाशास्त्र संगादीन सतस्त्यजन् सतस्तांश्चं श्रयं नित्यं वर्तेताध्वनि सत्सृते स्वामिनारायणाय स्वाहा सर्वेष्वेतेषु धर्मेषु यस्य यस्य च्युतिर्भवेत् वर्णाश्रमी यथा शास्त्रं कुर्यात् तत्तस्य निष्कृतिं स्वामिनारायणाय स्वाहा इत्थं मया ते जनयित्रिधर्मो वर्णाश्रमाणा विहितश्रुतूर्णां पृथक् पृथक् साधु निरूपितो वे ज्ञानस्य वक्ष्याम्यथ लक्षणं ते स्वामिनारायणाय स्वाहा इति श्रीसत्सङ्गीजीवने नारायणचरित्रे धर्मशास्त्रे प्रथमप्रकरणे हरिगीतायां वर्णाश्रमधर्मनिरूपणनाम त्रयस्त्रिंशोऽध्यायः स्वामिनारायणाय स्वाहा बोलो स्वामिनारायण भगवान की जय वर्णिवेशरमणीय दर्शनम मन्दहासरुचिराननाम्बुजं पूजितं सुरनरोत्तमेर्मुदा धर्मनन्दनमहं विचिन्तये ओम श्री कृष्णाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री वासुदेवाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री नरनारायणाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री प्रभवे नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री भक्तिधर्मात्मजाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री अजन्मने नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री कृष्णाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री नारायणाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री हरये नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री हरि कृष्णाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री घनश्यामाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री धार्मिकाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री भक्तिनंदनाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री बृहत्तधराय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री शुद्धाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री राधा कृष्ण इष्ट देवताय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री मरुत्सुत प्रियाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री काल भैरवाद्यति भीषणाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री जितेन्द्रियाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री सीताहाराय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री तीव्रवैराग्याय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री आस्तिकाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री योगेश्वराय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री योग कला प्रवृत्ते नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री
धैर्यवते नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री ज्ञानिने नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री परमहंसाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री तीर्थकृते नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री तीर्थिकार्चिताय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री क्षमानिधे नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री निद्राय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री ध्याननिष्ठाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री तपःप्रियाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री सिद्धेश्वराय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री तंत्राय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री ब्रह्म विद्या प्रवर्तकाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री पाषंडोच्छेदन पटवे नमः ओम श्री स्वामिनारायणाय स्वाहा ओम स्वरूपाचल स्थितये नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री प्रशांत मूर्ते नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री निर्दोषाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री असुर गुरुवादि मोहनाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री अतिकारुण्य नयनाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री ऊर्ध्वार्ध प्रवर्तकाय नमः स्वामिनारायणाय स्वाहा ओम श्री महाव्रताय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री साधुशीलाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री साधु प्रपूजकाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री अहिंसा यज्ञ प्रस्तोत्रे नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री साकार ब्रह्म वर्णनाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री स्वामीनारायणाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री स्वामिने नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री काल दोष निवारकाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम सस्यास्त्र व्यसनाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री सद्यः समाधि सिद्धिकारकाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री कृष्णार्चा स्थापन कराय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री कौलद्विषे नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री कलितारकाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री प्रकाश रूपाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री निर्दम्भाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री सर्वजीव हितावहाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री भक्ति संपोषकाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री वाग्मिने नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री चतुर्वर्ग फलप्रदाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री निर्मत्सराय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री भक्तवर्मणे नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री बुद्धिदात्रे नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री अतिपावनाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री बुद्धरते नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री ब्रह्मधाम दर्शकाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री पराजिताय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री आसमुद्रांत सतिकीर्तये नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री संस्कृति मोचनाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री उदाराय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री सहजानंदाय नमः ओम श्री स्वामिनारायणाय ओम श्री स्वाहा साध्वी धर्म प्रवर्तकाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री कंदर बदर बदलनाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री वैष्णव कृतकारकाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री पंचायतन सन्मानाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री नैष्ठिक व्रत पोषकाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री प्रगल्भाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री निस्पृहाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा सत्य प्रतिज्ञाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री भक्तवत्सलाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री अरोषणाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री दीर्घदर्शिने नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री षडूर्मि विजय क्षमाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री निरहंकृतये नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री अद्रोहाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री रुजवे नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री सर्वोपकारकाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री नियामकाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री उपशम स्थितये नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री विनयवते नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री गुरुवे नमः ओम श्री स्वामिनारायणाय ओम श्री स्वाहा अजातवैरिणे नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री निर्लोभाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री महापुरुषाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री आत्मदाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री
खंडितार्ष मर्यादाय नमः। ओम श्री स्वामिनारायणाय स्वाहा। ओम श्री व्यास सिद्धांत बोधकाय नमः। ओम श्री स्वामिनारायणाय ओम स्वाहा। श्री मनोनिग्रह युक्तिज्ञाय नमः। ओम श्री स्वामिनारायणाय स्वाहा। ओम श्री यमदूत विमोचकाय नमः। ओम श्री स्वामिनारायणाय ओम श्री स्वाहा। पूर्णकामाय नमः। ओम श्री स्वामिनारायणाय ओम श्री स्वाहा। सत्यवादिने नमः। ओम श्री स्वामिनारायणाय ओम स्वाहा। श्री गुणग्राहिणे नमः। ओम श्री स्वामिनारायणाय स्वाहा। ओम श्री गतस्मयाय नमः। ओम श्री स्वामिनारायणाय ओम स्वाहा। सदाचार प्रीतराय नमः। ओम श्री स्वामिनारायणाय स्वाहा। ओम श्री पुण्य श्रवण कीर्तनाय नमः। ओम श्री स्वामिनारायणाय स्वाहा। ओम श्री सर्वमंगल सद्रूप नाना गुण विचेष्टिताय नमः। ओम श्री स्वामिनारायणाय ओम श्री स्वाहा। स्वामी नारायणाय नमः। ओम श्री स्वामिनारायणाय ओम श्री स्वाहा। स्वामी नारायणाय नमः। ओम श्री स्वामिनारायणाय ओम श्री स्वाहा। स्वामी नारायणाय नमः। ओम श्री स्वामिनारायणाय स्वाहा। इति श्री जनमंगल नामावली समाप्ता। बोलो स्वामीनारायण भगवाननी जय। जय सद्गुरु स्वामी प्रभु जय सद्गुरु स्वामी। सहजानंद दयाळु सहजानंद दयाळु बलवंत बहुनामी प्रभु जय सद्गुरु स्वामी। चरण सरोज तमारा बंधु कर जोड़ी प्रभु बंधु कर जोड़ी। चरणे शीश धराती चरणे शीश धराती दुख ना क्या तोड़ी प्रभु जय सद्गुरु स्वामी। नारायण नर भ्राता द्विज कुल तनुधारी प्रभु द्विज कुल तनुधारी। पामर पतित उधार्या पामर पतित उधार्या अगणित नर नारी प्रभु जय सद्गुरु स्वामी। नित्य नित्य नौतम लीला करता अविनाशी प्रभु करता अविनाशी। 68 तीरथ चरणे 68 तीरथ चरणे कोटि गया काशी प्रभु जय सद्गुरु स्वामी। पुरुषोत्तम प्रगटनु जे दर्शन करशे प्रभु जे दर्शन करशे। काल कर्म थी छूटी काल कर्म थी छूटी कुटुंब सहित तरशे प्रभु जय सद्गुरु स्वामी। आयवसर करुणा निधि करुणा बहु कीधी वाले करुणा बहु कीधी। मुक्तानंद कहे मुक्ति मुक्तानंद कहे मुक्ति सुगम करी सीधी प्रभु जय सद्गुरु स्वामी। जय सद्गुरु स्वामी प्रभु जय सद्गुरु स्वामी। सहजानंद दयाळु सहजानंद दयाळु बलवंत बहुनामी प्रभु जय सद्गुरु स्वामी। बोलो स्वामीनारायण भगवाननी जय। अगर ये वीडियो आपको पसंद आया हो तो लाइक करें और शेयर करना मत भूलिए। सब्सक्राइब करें सरदार कथा चैनल को और बेल आइकॉन पर क्लिक करना मत भूलिए लेटेस्ट वीडियो सबसे पहले पाने के लिए।